सर्वं यद्भूतं यच्च भव्यं मामृतत्वस्येषाः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायावृश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यावृतं दिवि त्रिपादोर्ध्वौ पुरुषः पादोऽस्येह भवात्मनः ततो विश्वं यद्रामतु शासनानशने अपि तस्मात् विराजोऽयत विराजो अधिपुरुषः सजातो अत्यर्च्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्मैधमश्शरद्धरिः सप्तास्यासन् परितयः त्रिसप्तसमितः कृताः देवा यज्ञं तन्वानाः अबद्धनं पुरुषं पशुं तैर्यज्ञं बलिः शुक्लौक्षन्नु पुरुषं जातमग्रतः तेन देवा यजन्ता साध्यांशयश्च ये तस्माद्यज्ञात् सर्वहुतः शताज्यं